शलाचार्यं श्रीधरं शान्तं शलाचार्यं यतिं गुरुं श्रीनिवासं मुक्तिनारायणं रामानुजं भजे सच्चिदानन्दरूपाय विश्वोत्पत्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः शुक्लां ब्रह्मविचार परपरमां आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीं अभयदां जाड्यन्धकारापहां हस्ते स्फाटिकमेह कां विदधतिं पद्मासने संस्थितां वंदे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां ओम श्री गणेशाय नमः श्री सरस्वते नमः श्री वेदपुरुषाय नमः हरे ओम स्वस्ते न इंद्र वृद्धसरावाः स्वस्ति नः पूका विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातो प्रेखादस्वा मारुतः कृष्णे मातरः शोभञ्जाह्वानो बेधाते खोजकमायाः अग्ने जुह्वा मानवाः शोराचक्षसो विश्वेनो देवा आवासा गामन्नेह भद्रं कर्णेभिः श्रेणोयामा देवा भद्रं पश्येमाक्षाविर्जतराः स्थिरैरङ्गैस्तुष्टो गोसस्तानो भिर्भ्यासे माहिते वाहितं जादायोः शतमिन्नो शरदो अन्ते देवा जतरानश्चकरा जरासन् तानो नाम पुत्रासो जतरा पेतारो भवन्मान अध्यायो रेखाता इर्गन्तः आदितिर्द्यो रादितिरन् तारिक्षामादितिर्माता सा पिता सा पुत्राः विश्वे पञ्च जना आदितिर्जातमादितिर्जानितवम् जोः शान्तिरन् तारिक्षगो शान्तिः पृथिवे शान्तिरापः शान्तिरोखदायाः शान्तिः सपातायाः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्मा शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि जातो यातः सामेहासे ततो न अभयङ्कर सन्नः कोरपराजाप्य भयन्नः पशुभ्यः हरे
हरि ओम। सन्नो मित्र संवरुण सन्नो भवत्पर्यमा सन्न इंद्रो बृहस्पति सन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि तन्मा वदिष्यामि तन्मा मावेत् तद्वक्तारमावेत्। ओम शांति शांति शांति। सहनावतो सहनो भुनक्तो सह वीर्यं करवावहे तेजस्विनावधीतमस्तु मा द्विजावहे। ओम शांति शांति शांति। ओम काले वर्षतु पर्जन्यः पृथिवीशस्य सायिनी देशोऽयं क्षोभरहितो ब्राह्मणः सन्तु निर्भयाः। हरितवृक्षमयं मम भारतं जलसुपूरितमेव सदा भवे क्वचिदपि न भवेत् न प्रदूषणं क्वचिदपि न भवेद्धि प्रदूषणं। शान्तिर्भवतु।